ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। अयगतौ धातुः तस्य अय इत्यत्र यकारादुपरि वर्तमानः अकारः अनुनासिकः। अय अकारः उदात्तः, य इत्यनुदात्तः। य इत्यत्र अकारः अनुदात्तः, अ प्रथमः अकारः उदात्तः। धातोः उदात्तत्वात् तस्य इत् भवेत्। एका च उपदेशे अनुदात्तादिति इट् निषेधः नास्ति, तस्मात् सेट् धातुः। अपि च अत्र अनुदात्तत्वं वर्तते, तस्मात् अनुदात्तनित आत्मनेपदम् अयं धातुः अनुदात्तेत्, तस्मात् आत्मनेपदं भवेत्। अस्मात् धातोः आत्मनेपदं भवेत्, तस्मात् धातुरपि आत्मनेपदी इति कथ्यते। अयगतौ गत्यर्थकः धातुः। अयते तत्र लट् अय् लट् अय् शप् त टित आत्मनेपदानां टेरे अयते अयेते अयन्ते अयसे अयेथे अयध्वे अये अयावहे अयामहे इति सरलम्। अधुना अस्मात् पूर्वं केचन उपसर्गाः भवेयुः। प्र उपसर्गः अयते, अत्र कश्चन विशेषः वर्तते। प्र उपसर्गपूर्वकः अयधातुः, अथवा परा उपसर्गः अयते। प्र उपसर्गः वा परा इति उपसर्गः वा वर्तते चेत् कश्चन विशेषो वर्तते, सः अधुना द्रष्टव्यः। उपसर्गस्य अयतौ, उपसर्गस्य अयतौ इति सूत्रम्। सप्तम्यन्तं रः लः रः इति षष्ठ्यन्तं, लः इति प्रथमान्तं। रः नाम र प्लस नस् रः इति भवेत्। लः नाम लकारादुपरि तत्र अकारः वर्तते, अकारः उच्चारणार्थः। लः इति भवेत्। रः लः
उपसर्गस्य रः नाम रेफस्य स्थाने लः नाम लकारः आदेशः अयतौ परे अयतौ नाम अयधातौ इत्यर्थः अयति इति भवेत् अय प्लस ष्टिप् अय ष्टिप् ष्टिप् इति धातुनिर्देशे ष्टिप् प्रत्ययो भवति इक्ष्टिपौ धातुनिर्देशे इति अय ष्टिप् ष्टिप् इति कृत् प्रत्ययः अयति इति भवेत् तस्य प्रथमान्तं रूपम् अयतिः इति भवेत् सप्तम्यन्तम् अयतौ इति भवेत् ष्टिप् इत्यस्य अर्थः कः धातुः इति अय धातुः इत्यर्थः अयतिः नाम अयधातुः इति अयतौ नाम अयधातौ परे तो अयति परस्य उपसर्गस्य यो रेफः तस्य लत्वं स्यात् अयति परस्य नाम अयधातु परस्य अयधातुः परः यस्मात् सः अयति परः इति बहुव्रीहि समासः अयति परस्य नाम अयधातु परकस्य इत्यर्थः तादृशस्य उपसर्गस्य अवयवः यः रेफः वर्तते रेफः नाम रकारः रकारः इति प्रायः अस्माभिः न उच्यते रेफः रस्य रात् इफः इफ प्रत्ययः क्रियते तस्मात् रेफः इति तस्य लत्वं स्यात् नाम लकारः आदेशो भवेत् इत्यर्थः प्र इति उपसर्गः अस्य उपसर्गसंज्ञा कथं भवेत् केन सूत्रेण उपसर्गाः क्रियायोगे इति उपसर्गसंज्ञा वर्तते प्र अयते अत्र रेफः वर्तते रेफादुपरि रेफात् परः अयधातुर्वर्तते तस्मात् रेफस्य स्थाने लत्वं लकारः आदेशो भवेत् ल अयते प्लायते प्लायते इति भवेत् तथैव परा अयते इत्युक्ते रेफस्य स्थाने लकारः पला अयते पलायते पलायते नाम रन्स अवे इत्यर्थः अध्ययनात् पलायते व्याकरणात् पलायते अयधातोः लिट् लकारे किं रूपं स्यात् तत्र किञ्चित् सूत्रं वर्तते नंबर
लिटि आम प्रत्ययः परः धातोः दयायासश्च आस इत्येव क्रियते। दया अत्रापि अकारः वर्तते। दया अय आस दयायासश्च दय इति न दय इति धातुः किन्तु तत्र सूत्रे दया इत्येव वर्तते। दय आसः पंचम्यन्तं परः दय अय आस इति समाहारद्वन्द्वः। परः किम् आम प्रत्ययः लिटि परे दय अय आसः परः आम प्रत्ययः लिटि परे। दय धातुः तत्र दय धातुः इति दय दानगतिरक्षणेषु इति धातुर्वर्तते। दय दानगतिरक्षणेषु इति कश्चन धातुः धातुपाठे विद्यते। अय धातुः वर्तमानः। आस धातुः आस उपवेशने इति धातुर्वर्तते। आस्ते इति आस उपवेशने धातुः। एतेभ्यः धातुभ्यः दय अय आस एतेभ्यः धातुभ्यः आम प्रत्ययः स्यात् लिटि परे। यथा पूर्वमपि अस्माभिः केचन धातवः दृष्टाः। गुपू धूप विच्छिपणिपणिभ्य आयः इति किञ्चित् सूत्रं वर्तते। न तत्र तु आय प्रत्ययः आम न। कास्यनेका च आम वक्तव्यः इति सूत्रम् आसीत्। इजादेश्च गुरुमतो नृच्छः इति सूत्रं दृष्टम्। तथैव इजादिः यः गुरुमान् धातुः तस्मादपि आम प्रत्ययः भवति। तथैव दय अय आस एतेभ्योऽपि धातुभ्यः आम प्रत्ययः भवति लिटि परे। एभ्यः आम स्यात् लिटि दय अय आम लिट्। अधुना किं भवेत्? आम इति सूत्रं वर्तते। आम आमः आमः इति सूत्रं वर्तते। आमः परस्य लुक्।
ऐ आम् लिट् इत्यस्य लुक् भवेत्। ततः परः सुबुत्पत्तिर्भवेत्। सु आम् इति कृदन्तं भवति। कृदन्तत्वात् तस्य प्रातिपदिकत्वात् सुबुत्पत्तिः सौजस् इत्यादि सुबुत्पत्तिः। ततः पुनरपि आमः इति सुपः अपि लुक्। पुनरपि आमः तस्यापि लुक् भवति। अय प्लस आम्, अयि आम् कृञ्चानुप्रयुज्यते लिटि। दयाम् इति भवेत्। दयां कृ लिट् अयाम् इति अयां कृ लिट्। तत्र किं भवति इति सर्वे जानन्ति। अयाञ्चक्रे अयाञ्चक्राते अयाञ्चक्रिरे कृ धातोः अनुप्रयोगः। एवमेव भूधातोरप्यनुप्रयोगो भवति। एवमेव अस्य धातोरप्यनुप्रयोगोऽपि भवति। अयां बभूव, अयामास। एवं कारे किं भवेत्? अयिता, तत्र इट् भवेत्। तास् शताशीलुटोः इति तास्। लुटः प्रथमस्य डारौरसः इति डारौरसः। इडागमः अर्धधातुकस्येड्वलादेः इति। अयिता, अयिता, अयितारौ, अयितारः। एवं लिटिरूपाणि भवेयुः। सरलं लुटिरूपाणि भवेयुः। लृट् तत्र स्य इति वलादिरार्धधातुकः। वलादि आर्धधातुकं। तस्मात् इट् धातोरपि उदात्तत्वात् सेट्, तस्मात् इडागमो भवेत्। अयिष्यते, अयिष्येते, अयिष्यन्ते इति रूपाणि भवेयुः। लोट्, लोटि रूपाणि किं भवेयुः? अयताम्, अयताम्, अयेताम्, अयन्ताम्, अयस्व, अयेथाम्, अयध्वम्, अयै, अयावहि, अयामहै। एवं रूपाणि भवेयुः। धातोः अजादित्वात् आडागमो भवेत्। आयेत इति भवेत्। आयेत, आयेत, आयेयाताम्, आयेत इति न, आयत, आयत, आयेताम्, आयन्त, आयन्त। एवं रूपाणि भवेयुः। तत्र विशेषः कश्चिन्नास्ति। यथा अन्ये धातवः तथैव रूपाणि भवेयुः। आयत, आयेताम्, आयन्त। एवमेव विधिलिङ् अयेत, अयेयाताम्, अयेरन् इति भवेयुः। आशीर्लिङ् अयिशीष्ट, अयिशीयास्ताम्, अयिशीरन् इति रूपाणि। आशीर्लिङ् मध्यमपुरुषबहुवचने तत्र विकल्पः स्यात्। विभाषेटः इति सूत्रं वर्तते। तत्र इणः परस्य इटः परः यः शीध्वं लुङ् लिट् वर्तते। शीध्वं वा लुङ् वा लिट् वा लिडादेशो वा लुङादेशो वा स्यात्। तत्र धकारस्य ढकारः विकल्पेन स्यात्।
तस्मात् ऐषीध्वम् ऐषीध्वम् इति रूपद्वयं स्यात्। लुङ्लकारः लुङि तत्रापि लुङि आयुष्ट इति स्यात्। आयुष्ट आयुषाताम् आयुषत आयुष्ठाः आयुषाथाम् आयुध्वम् आयुध्वम् इति विकल्पः स्यात्। आयुषि आयुष्वहि आयुष्महि इति स्यात्। द्रष्टव्यं किं लुङ् तत्र आयुषाथाम् आयुध्वम् आयुध्वम् इति स्यात्। आयुषि आयुष्वहि आयुष्महि इति। कारः आयुष्यत आयुष्येताम् आयुष्यन्त इति। तौ धातुः द्युतदीप्तौ द्युतदीप्तौ धातुः अत्र स्वरः कः? दीप्त्यर्थकः। दीप्ति नाम प्रकाशः। द्योतते द्युतदीप्तौ। सरलानि वर्तन्ते। द्युत त त इत्यत्र टित आत्मनेपदानां टेरे इति ते इति भवेत्। द्युत ते द्युत द्युत त द्युत शप् अ ते इति भवेत्। अत्र सार्वधातुकं वर्तते। धातुके परे पुगन्तलघूपधस्य च इति अत्र लघूपधगुणो भवेत्। पुगन्तलघूपधस्य च इति लघूपधगुणः। द्योत द्योत अ ते इति भवेत्। द्योतते द्योतते द्योतेते द्योतन्ते द्योतसे द्योतेथे द्योतध्वे द्योतावहे द्योतामहे इति। द्युतिस्वाप्यो संप्रसारणम् इति सूत्रम्। द्युतिस्वाप्यो संप्रसारणम्। स्वप् इति धातुः निच् निजन्तः स्वप् धातुः स्वापि इति भवेत्। स्वापि द्युतिस्वाप्योः संप्रसारणम्। द्युति
स्वाप्योः संप्रसारणं नंबर 67 अभ्यासस्य ज्योतिस्वाप्योः अभ्यासस्य संप्रसारणं अनयोः अभ्यासस्य संप्रसारणं स्यात् द्युतिस्वाप्योः इत्यर्थः। द्युतिस्वाप्योः अभ्यासस्य, अभ्यासः नाम पूर्वोऽभ्यासः इति सूत्रं वर्तते। पूर्वः अभ्यासः, अभ्यासस्य संप्रसारणं, संप्रसारणं नाम किम्? इग्गणः संप्रसारणम् इति सूत्रं वर्तते। इग्गणः संप्रसारणं, यणः स्थाने इक् आदेशः, तत्र प्रयुज्यमानः आदिश्यमानः इक् अपि संप्रसारणम् इति कथ्यते। द्युत लिटः स्थाने किम् आदेशो भवेत्? द्युत त लिटस्तझयोरेशिरेच् इति सूत्रं वर्तते। तस्मात् द्युत एष् आदेशः ए इति। लिटिधातोरनभ्यासस्य इति सूत्रं वर्तते। तस्मात् द्युत ए इति भवेत्। द्युत ए। द्युत इति दकारः यकारः वर्तते। उ एवं लिखामि। अधुना ए इति लिट् वर्तते। इदम् अयम् अभ्यासः, अस्य अभ्याससंज्ञा पूर्वोऽभ्यासः इति। अत्र अभ्यासस्य संप्रसारणं भवेदिति सूत्रं वर्तते। द्युतिस्वाप्योः संप्रसारणं। संप्रसारणं कस्य स्थाने भवति? यकारस्य स्थाने एव भवति। अभ्यासस्य यः यकारः वर्तते, यणः स्थाने संप्रसारणं भवति। य व र ल एतेषां स्थाने एव भवेत्। अत्र यकारः वर्तते, तस्य स्थाने संप्रसारणं किम्? इकारः। तस्य स्थाने, यकारस्य स्थाने इकारस्य आदेशो भवेत्। द्युतिस्वाप्यो संप्रसारणं दकारः इकारः उकारः एवं भवेत्। अधुना किञ्चित् अन्यत् सूत्रं भवति। संप्रसारणाच्च, संप्रसारणाच्च संप्रसारणाच्च। इदं सूत्रं यण् सन्धेः
अपवादं भवति, सम्प्रसारणम् अपवादो न भवति। अत्र यण्सन्धिः प्राप्तः किन्तु सम्प्रसारणाच्च इति सूत्रं भवति। अत्र पूर्वरूपस्य एकादेशो भवति। पूर्वरूपम् एकः आदेशो भवेत्। इकार उकारयोः इकारः एकादेशो भवेत्। दकारः इकारः द्युत् ए दिद्युते दिद्युते तथैव दिद्युताते दिद्युतिरे दिद्युतिषे तत्र इट् दिद्युते दिद्युतिवहे दिद्युतिमहे इति दिद्युते दिद्युताते दिद्युतिरे इत्यादीनि रूपाणि। अधुना लुट् लकारः तास् प्रत्ययः आर्धधातुकस्य ड्वलादेः इति इडागमः इतास् इति भवेत्। द्युत इतास् त इति भवेत्। तत्र इतास् इति आर्धधातुकं पुगन्तलघूपधस्य इति लघूपधगुणः द्योतितास् इति भवेत्। द्योतितास्त लुटः प्रथमस्य डारौरसः इति डा आदेशः डित्वसामर्थ्यादभस्यापिटेर्लोपः इति द्योतिता इति भवेत्। द्योतिता द्योतितारौ द्योतितारः द्योतितासे द्योतितासाथे द्योतिताध्वे द्योतिताहे द्योतितास्वहे द्योतितास्महे। तत्र कानि सूत्राणि भवन्ति इति अस्माभिः एधधातौ दृष्टानि वर्तन्ते। तत्र थासः से इति सूत्रं वर्तते। थासः से इति सूत्रं वर्तते। एधिताहे तत्र ज्योतिष्यते ज्योतिष्येते इति भवेयुः सरलानि। तत्रापि लघूपधगुणो भवेत् पुगन्तलघूपधस्य इति। लोट् लकारः द्योततां द्योतेतां द्योतन्ताम् इति। अद्योतेताम् अद्योतन्त इति लङ्लकारे रूपाणि। विधिलिङ्ग द्योतेत द्योतेयातां द्योतेरन् इति रूपाणि। आशीर्लिङ्गि द्योतिषीष्ट द्योतिषीयास्तां द्योतिषीरन् द्योतिषेष्ठाः द्योतिषीयास्थाम् इत्यादीनि रूपाणि भवेयुः। ज्योतिषी ध्वम् तत्र इण् नास्ति, अङ्गः इणन्तम् अङ्गं नास्ति, तस्मात् तत्र विभाषेटः इति न प्रवर्तते। ज्योतिषी ध्वम् इत्येव वर्तेत। तत्र मूर्धन्यादेशस्य अवसरः नास्ति। लुङ्लकारः लुङि सूत्रं वर्तते। द्युद्भ्यो लुङि अधुना धातुपाठि द्युतधातुः धातुपाठे कुत्र वर्तते इति पश्यतु।
द्युतदीप्तौ तत्र तस्मात् पूर्वम् अथ द्युतादयः इति लिखितं वर्तते। अथ द्युतादयः इति तत्र भादिगणे एव कश्चन गणः वर्तते, द्युतादिगणः इति। अथ द्युतादयः इति द्युतादिगणः वर्तते। द्युतादयः धातवः। द्युतदीप्तौ श्वेतावर्णे निमिदास्नेहने निष्विदास्नेहस्य मोचने च रुचदीप्तावभिप्रीतौ च एवं गत्वा कुत्र अवसीयते स्रम्भु न स्रम्भु अपि न द्युतादयः अन्य ततः परः ततः परं तत्र द्युतादयो वृतादयश्च वृत्ताः इति लिखितं वर्तते खलु। कृपुसामर्थ्ये पर्यन्तं कृपुसामर्थ्ये यावत् तावत्पर्यन्तं द्युतादयः। द्युतदीप्तौ इत्यारभ्य कृपुसामर्थ्ये इति यावत् द्युतादयः धातवः। एते धातवः सर्वेपि द्युतादयः एव। परस्य लुङः विकल्पेन परस्मैपदं भवेत्। यद्यपि एते सर्वेपि धातवः आत्मनेपदिनः भवन्ति, तस्मात् उत्सर्गतः एतेभ्यः धातुभ्यः आत्मनेपदं भवेत्। किन्तु लुङि एतेभ्यः धातुभ्यः विकल्पेन लुङः आदेशः परस्मैपदः वा भवेत् विकल्पेन। द्युभ्यः लुङि नंबर 1 द्युभ्यः लुङि परस्मैपदम् वा कर्तरि कर्तरि धातवः इति तु अत्र न स्यात्। धातुभ्यः पंचम्यन्तं लुङि इति सप्तम्यन्तं वर्तते सूत्रे, किन्तु तत् सप्तम्यन्तं षष्ठ्यन्ततया विपरिणीयम्। लुङः कर्तरि लुङः कर्तरि लुङः स्थाने परस्मैपदं वा स्यात्। यः आदेशो भवति सः लुङः स्थाने भवेत्, तस्मात् लुङः स्थाने परस्मैपदं वा भवेत् इति।
द्युतादिभ्यः लुङः परस्मैपदं वा स्यात्। अत्र द्युद्भ्यः इति बहुवचनं वर्तते। बहुवचनसामर्थ्यात् द्युत आदिः द्युतादिः इत्यवगम्यते। द्युतादिभ्यः धातुभ्यः लुङि लुङः लुङः स्थाने परस्मैपदं वा स्यात्। परस्मैपदम अपरम आत्मनेपदम। परस्मैपदपक्षः आत्मनेपदपक्षः इति उभौ पक्षौ द्रष्टव्यौ भवतः। किञ्चित् अन्यदप्यत्र स्मर्तव्यं भवति। पुषादिद्युताद्युदितः परस्मैपदेषु इति सूत्रं वर्तते। तत्र किमुक्तमासीत्? च्लेः अङ् आदेशः। एते द्युतादयः वर्तन्ते। द्युतादिभ्यः अपि च्लेः स्थाने सिच् न भवति, च्लेः स्थाने अङ् आदेशो भवेत्। अयमप्यत्र विशेषः स्मर्तव्यो भवति। द्युत लुङ् अधुना आदौ परस्मैपदपक्षः दृश्यते। द्युत ति द्युत च्लि ति। चलि इत्यत्र लुङः ति इत्यत्र इतश्च इति इकारस्य लोपो भवेत्। द्युत च्लि च्लेः सिच्, किन्तु अत्र सिच् न भवति, अङ् भवेत्। च्लेः अङ्। पुषादिद्युताद्युदितः परस्मैपदेषु। पुषादि द्युताद्युदितः परस्मैपदेषु इति सूत्रं वर्तते। च्लेः स्थाने अङ् आदेशो भवेत्। द्युत अङ् इति अत्। अङ् इत्यस्य ङित्वात् अत्र लघूपधगुणः न भवेत्। किङिति च इति लघूपधगुणः निषिध्यते। अडागमः अद्युतत् इति भवेत्। अद्युतत् अद्युतत् अद्युतताम् अद्युतन्। अद्युतत् अद्युतताम् अद्युतन्। अद्युतः अद्युततम् अद्युतत अद्युतम् अद्युताव अद्युताम। एतानि रूपाणि परस्मैपदे परस्मैपदपक्षे एतानि रूपाणि भवेयुः। आत्मनेपदपक्षे कानि रूपाणि इति द्रष्टव्यानि। इस्त ष्टुत्व मूर्धन्यादेशः षत्वं ष्टुत्वञ्च अद्योतिष्ठ। अद्योतिष्ठ अन्यानि सरलानि। अद्योतिष्ठ अद्योतिषाताम् अद्योतिषत। अद्योतिष्ठाः अद्योतिषाथाम् अद्योतिध्वम्। अद्योतिध्वम् इति भवेत्। अद्योतिध्वम्। अद्योतिषि अद्योतिष्वहि अद्योतिष्महि इति भवेत्। अद्योतिषि
अद्योतश्वहि अद्योतश्महि इति। इति भवेत्। तत् कस्मात् इत्युक्ते तत्र इडागमो वर्तते। अत्र एवं भवति। द्युत इस् ध्वम् इत्यस्ति, एवमस्ति। तत्र लघुपधगुणः द्योत् इस् ध्वम् इत्यस्ति। अधुना सकारस्य लोपो भवेत्। कथं? धी च सस्य लोपो भवति। द्योत् इ ध्वम्। अत्र यः इहि वर्तते, अयम् एतदपेक्षया अस्य अङ्गत्वम्, अङ्गस्यैव भागो भवति। एतत् सर्वम् अङ्गः। अद्योति इति अङ्गः। एतस्मात् परः ध्वम् इति वर्तते। तस्मात् इणन्तः अङ्गः। इणन्तादङ्गादुपरि ध्वम् इति वर्तते, लुङ् वर्तते। तस्मात् तत्र ध्वम् इति आदेशो भवति। अत्र इणः परः इट् नास्ति, इण् अन्तः अङ्गः वर्तते। इदं प्रत्ययम् अयम् इट् अस्य अवयवः न भवति। अयम् इट् तु इस् इत्यत्र अवयवः, सिचः अवयवः इट्। अयम् इट् अस्य अवयवः न भवति, किन्तु तस्मात् एतत् सर्वमपि मिलित्वा अस्य अङ्गं भवेत्। तस्मादत्र इणन्तम् अङ्गं वर्तते। तस्मादुपरि यः लुङ् वर्तते तस्य मूर्धन्यादेशो भवेत्। अद्योतिध्वम् इति भवेत्। लृङ्लकारः सरलः। अद्योतिष्यत, अद्योतिष्येताम्, अद्योतिष्यन्त इत्यादयः। अन्ये केचन धातवः प्रायः तेषां प्रक्रिया एवमेव वर्तन्ते। एवं श्वितावर्णे, श्वितावर्णे इति धातुः वर्णः रागकरणं यथा प्रासादं श्वेतते, वैट् वाशिङ्ग् इति कथ्यते खलु। रागकरणं वैट् वाशिङ्ग् इति आङ्ग्लभाषया यदुच्यते। सुधादिभिः उपलिप्य श्वेतं करोति इत्यर्थः। सुधा नाम सुण्ण, सुधाखण्डः सुण्ण इति कथ्यते। कर्णाटभाषया सुण्ण इति कथ्यते। लैम्, लैम् इत्यस्ति। चूना, चूना, चूना लगाना। श्वेतावर्णे। निमिदास्नेहने, निमिदास्नेहने, स्नेहनं नाम स्निग्धत्वकरणं। स्निग्धत्वकरणं मेकिंग इट स्टिकी।
यदि कश्चन किञ्चित् चूर्णं वर्तते तत्र किञ्चित् जलं वा पयः वा मेलयित्वा तस्य निमिदा स्नेहने निष्विदा स्नेहनमोचनयोः इति स्नेहनं मोचनम् इति अर्थद्वयं वर्तते तस्य। स्नेहनार्थेऽपि प्रयुज्यते, मोचनार्थेऽपि। मोचनं नाम त्यागः इत्यर्थः। मोहनयोरित्येके एके जनाः, एके वैयाकरणाः अस्य स्नेहनमोहनयोः इति अर्थं पठन्ति। निक्ष्विदा चेत्येके, निष्विदा इत्यस्य स्थाने निक्ष्विदा इति धातुं केचन पठन्ति इत्यर्थः। एतत् सर्वम् अस्माभिः द्रष्टव्यमिति न भाति। प्रायः एतेषां प्रयोगः विरलः वर्तते। रुचदीप्तावभिप्रीतौ च, दीप्तौ अभिप्रीतौ। दीप्तिः नाम प्रकाशनम्, अभिप्रीतिः नाम प्रीतिः। रोचते, मह्यं रोचते इति कथ्यते। रोचते, रोचेते अयं धातुः प्रयुज्यते। उभयोः अर्थयोरपि अस्य प्रयोगः ग्रन्थेषु दृश्यते, वाङ्मये दृश्यते, अस्य प्रयोगः साहित्ये दृश्यते। रोचते, अरुचत् एवमपि भवितुमर्हति। अरुचत्, अरोचिष्ट उभयथापि लुङि प्रयोगो भवेत्। रुरोच, घुटपरिवर्तने, परिवर्तनं नाम एकस्यैव वस्तुनः सर्वतोभावेन घर्षणम्। घुटपरिवर्तने इति धातुः। शुभदीप्तौ, शोभते, शुभदीप्तौ। क्षुभसञ्चलने, क्षोभते, क्षुभधातु, सञ्चलनम् इत्यर्थः। शेकिङ्ग्, स्वभावत्यागेन वर्तनम् इति तस्य व्याख्यानं कृतम्। क्षुभते, क्षोभते नाम स्वभावं त्यक्त्वा वर्तते इत्यर्थः। नभ तुभ हिंसायां, नभ तुभ द्वौ धातु वर्तेते। स्रंसु भ्रंसु ध्वंसु अवस्रंसने, अवस्रंसनं नाम स्खलनं, स्लिपिंग। स्रंभु विश्वासे, स्रंभु नाम विश्वासः। वृतुवर्तने, वृतुवर्तने धातुः अस्माभिर्द्रष्टव्यः। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।